कंससुतं देवं कंसचाणूरमर्दनम् देवकी परमानन्दम् कृष्णं वन्दे जगद्गुरुम्। अगसी पुष्पसङ्कासम् हारनूपुरशोभितम् रत्नकङ्कणकेयूरम् कृष्णं वन्दे जगद्गुरुम्। कुटिलालकसंयुक्तम् पूर्णचन्द्रनिभाननम् विलसत्कुण्डलधरम् कृष्णं वन्दे जगद्गुरुम्। मन्दारगन्धसंयुक्तम् चारुहासं चतुर्भुजम् बर्हिपिञ्छावचूडाङ्गम् कृष्णं वन्दे जगद्गुरुम्। उत्फुल्लपद्मपत्राक्षम् नीलजीमूतसन्निभम् यादवानां शिरोरत्नम् कृष्णं वन्दे जगद्गुरुम्। रुक्मिणीकेयसंयुक्तम् पीताम्बरसुशोभितम् आवाप्ततुलसीगन्धम् कृष्णं वन्दे जगद्गुरुम्। गोपिकानां कुचद्वन्द्वम् कुङ्कुमाङ्कितवक्षसम् श्रीनिकेतं महेश्वासम् कृष्णं वन्दे जगद्गुरुम्। श्रीवत्साङ्कं महोरस्कम् वनमालाविराजितम् शङ्खचक्रधरं देवम् कृष्णं वन्दे जगद्गुरुम्। कृष्णाष्टकमिदं पुण्यम् प्रातरुत्थाय पठेत् कोटिजन्मकृतं पापं स्मरणेन विनश्यति। हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे। इति श्रीकृष्णाष्टकस्तोत्रं सम्पूर्णम्। एतत् सर्वं श्री परशुरार्पणमस्तु।